चण्डिदेवतायै नमः। श्रीदेवी शरन्नवरात्रि महोत्सवे पञ्चमदिने प्रातःकाले विशेषपूजां च करिष्ये। ध्यायामि, ध्यानं समर्पयामि, आवाहयामि। ॐ श्रिय जातश्रियाणि व्याय श्रियं वयोशरतृभ्योदादि श्रियं वदानां तत्त्वमायन् भवन्ति तच्चा समिदामि तद्रौ आयातु भगवती स्वर्णवर्णसगणा सैन्य श्री परम पुरुष सहाय सहदेवताभिर्मन्युताम् अस्तु कृतोनुच्चानुगामिनीं भगवन्तं ॐ श्रीमावाहयामि, धृतिमावाहयामि, पवित्रीमावाहयामि, गौरीमावाहयामि, मणिमावाहयामि। ॐ श्रीललिता परमेश्वरी स्वरूपस्य महाचण्डीदेवतायै मावाहयामि। आसनार्थं।